नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो कुम्बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणस्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मदघूर्णितलोचनः। उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः। सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिहतिरच्युतोऽमृतमक्षरः। अप्रतर्क्योऽक्षयो जयो नाधारो नामयो मलः। अमेयसिद्धिरद्वैतमघोरोऽग्निसमाननः। अनकारोऽब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठमाधार आधाराधेयवर्जितः। आखुखेतन आशापूरक आखुमहारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्री ऋक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलमण्डितः। इद्मप्रिय इडाभाग इडावानिन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानप्रिय इतिहा। ईषणात्रयकल्पान्त ईहा मात्रविवर्जितः। उपेन्द्र उडुबृन्मौलिरुडुनाथकरप्रियः। उन्नतानन उत्तुङ्ग उदारस्त्रिदशाग्रणीः। ऊर्जस्वानूष्मलमद ऊहापोहदुरासदः। ऋग्यजुस्सामनयन वृद्धिसिद्धिसमर्पकः। ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः। लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषाम्। लुप्तश्रीर्विमुखार्चानाल्लूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्री रेधिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेष ऐरावतसमाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्यधैर्य औन्नत्यनिःसमः। अङ्कुशस्सुरनागानामङ्कुशाकारसंस्थितः। असमस्तविसर्गान्तपदेषु परिकीर्तितः। कमण्डलुधरः कल्पः कपर्दीकलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकारः कूष्माण्डगणनायकः। कारुण्यदेहकपिलः कथकः कटिसूत्रभृत्।